ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र अजन्तपुल्लिङ्गप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र नवाशीतितमः पाठः अथवा नवाशीतः पाठः प्रवृत्तः। अस्मिन् पाठे तत्र एकारान्तानां शब्दानां विषये आदौ वयं पठितवन्तः। तत्र से स्मृते इति अनयोः द्वयोः एकारान्तयोः शब्दयोः सम्बोधने विशेषेण विचारः तत्र अस्माभिः कृतः। सयौसयः इति तु प्रथमायां तत्र रूपाणि दृष्टानि। ततः च परं तत्र सम्बोधने उक्तम् एङ्ह्रस्वात् सम्बुद्धेः इत्यनेन तत्र लोपः भवति इति। सु इत्यस्य लोपः भवति। अतः हेसेः एङ्ह्रस्वात् सम्बुद्धेः इत्यनेन सम्बुद्धेः लोपः भवति। हेसे इति रूपं भवति। हेसेः इति न हेसे इति। ततश्च तत्र सेः सयौसयः सयं सयौसयः सयासेभ्यां सेभिः सये सेभ्यां सेभ्यः सयः सेभ्यां सेभ्यः सयः सयोः सयां सयि सयोः सेषु। एवमेव स्मृतेः स्मृतयौ स्मृतयः स्मृतयं स्मृतयौ स्मृतयः स्मृतया स्मृतेभ्यां स्मृतेभिः स्मृतये स्मृतेभ्यां स्मृतेभ्यः स्मृतयः स्मृतेभ्यां स्मृतेभ्यः स्मृतयः स्मृतयोः स्मृतयां स्मृतयि स्मृतयोः स्मृतेषु इत्येवं स्मृते इति एकारान्तस्य अपि रूपाणि अस्माभिः तत्र दृष्टानि। ततः तत्र अग्रे व्याख्यायां कश्चन विशिष्टः विचारः उक्तः पठितः। नाम अत्र सन्निपातपरिभाषाविरोधः न भवति। सन्निपातपरिभाषाविरोधः अत्र नास्ति एव। तत्र विभिन्नानि ज्ञापकानि विभिन्नानि प्रामाण्यानि च दत्तानि। तत्र प्रत्ययलोपे प्रत्ययलक्षणम् इत्यनेन जस् प्रत्ययः तथापि तत्र उत्पन्नः अथवा सः लक्षणत्वमाश्रित्य तत्र तिष्ठत्येव। अतः तत्र सम्बुद्धिलोपः तु भवत्येव इति प्रतिपादितं। तदनन्तरम् ओकारान्ताः शब्दाः अस्माभिः आरब्धाः। तत्र गोतोणित इति आदौ सूत्रं पठितं। तत्र गोशब्दात् परं सर्वनामस्थानं णिद्वत् स्यात् इति तस्य अर्थः दृष्टः। प्रथमाविभक्तेः एकवचने गौः नाम वृद्धिः भवति सुप्रत्यये परतः ओ स्थाने औ इति वृद्धिः भवति। गौस् गौ सस्य ऋत्वे विसर्गे सति गौः इति रूपं सिद्धं भवति। द्विवचने गावौ इति रूपं, बहुवचने च गावः इति रूपं तत्र भवति। ततः तत्र अमिपरतः शशिपरतः च विशिष्टा काचित् व्यवस्था अस्माभिः तत्र दृष्टा। तत्र नाम औतों शसोः इति सूत्रम् अस्माभिः पठितं। तस्य ओकारात् अंशसोः अचिपरे आकारः इति एकादेशः भवति इति अर्थः अस्माभिः दृष्टः। ततश्च शसासाहचर्यात् सुबेव अत्र गृह्यते इति च अपि तत्र उक्तम्। ततः अचिनवम् इत्यत्र मिपः स्थाने यः अम् इति आदेशः जातः भवति तस्य नाम तस्मिन् परतः तु अत्र पूर्वपरयोः स्थाने आत् इति आदेशः नाम आ इति आदेशः न भवति इति तत्र पठितं। यथा अचिनवम् इत्यत्र तद्वत् तत्र असुनवम् इत्यत्र तत्र सु इति धातुः भवति। सुनोति इत्यस्य लङ् वर्तते, सः असुनवम् इति इत्यपि तत्र मूले एव उक्तम्। गां गावौ गावः इति इमानि त्रीणि रूपाणि तत्र अस्माभिः साधितानि। तत्र तृतीया विभक्तेः एकवचनस्य रूपमपि साधितं गवा इति।
तत्र अवादेशः एव गोशब्दात् टा प्रत्ययः परतः भवति तस्य आ इति अवशिष्यते गो इत्यत्र यः ओकारः तस्य स्थाने अव् इति आदेशः भवति गव् आ मेलनेन गवा इति रूपं तत्र सिद्धं भवति इति अस्माभिः तत्र पठितं। ततश्च तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिः इत्थम् अस्माभिः दृष्टा गा इति असर्वनामस्थानत्वां नाणिद्वत्वं नाभिवृद्धिः औतों रसोः इत्यात्वम् इति भावः तादावचि अवादेशं मत्वा आह गवा सम्यक् इति एतावान् विषयः अस्माभिः गते पाठे पठितः। अयं 89तमः पाठः आसीत् इत्युक्तमेव अधुना तावत् अजन्तपुल्लिङ्गप्रकरणस्यास्य 90तमः पाठः आरब्धः भवति। तत्र अस्माभिः अग्रे पठनीयं वर्तते। व्याख्याता कथयति गवे इति मूले पश्यन्तु गवे इति रूपं चतुर्थीविभक्तेः एकवचनस्य प्रदत्तं वर्तते यतोहि तत्र तृतीयाविभक्तिं यावत् अस्माभिः रूपाणि दृष्टानि गवा द्विवचने गोभ्यां बहुवचने गोभिः इति। ततः तत्र चतुर्थीविभक्तेः एकवचने गवे इति रूपं तत्र मूले प्रदत्तं तत्रापि ङे प्रत्ययः भवति नाम ङे प्रत्यये परतः तत्रापि गो इत्यत्र विद्यमानः यः ओकारः तस्य स्थाने अवादेशः भवति ग अव् ए गवे इति रूपं तत्र सिद्धं भवति। समीचीनं। ततः अग्रे कथयति गोरिति मूले उक्तं गोः इत्यादि गोः इति पञ्चमीविभक्तेः एकवचनान्तं भवति परन्तु तत्र चतुर्थीविभक्तेः द्विवचने गोभ्याम् इति पूर्ववत् रूपं भवति भ्यामि सति भ्यसि च सति गोभ्यः इति रूपं भवति सस्य ऋत्विसर्गे सति गोभ्यः इति सिद्ध्यति। ततश्च तत्र पञ्चमी विभक्तिः अस्ति तत्र गो शब्दात् ङसि प्रत्ययः तस्य अस् अवशिष्यते। अग्रे कथयति व्याख्याता ङसिङसोश्चेति पूर्वरूपमिति बहवः तेन पूर्वरूपं भवति ङसि परतः ओ अपि च अ अनयोः स्थाने पूर्वरूपम् ओ इति एव भवति। अतः तत्र गो अस् गोस् सस्य ऋत्विसर्गे सति गोः इति रूपं तत्र सिद्धं भवति। समीचीनम्। ततश्च तत्र ततः द्विवचने भ्यामि सति गोभ्याम् इत्येव रूपं बहुवचने भ्यसि सति गोभ्यः इत्येव रूपम् इति पञ्चमी विभक्तिः। षष्ठीविभक्तेः एकवचने अपि गोः इत्येव रूपं भवति गोशब्दात् ङस् प्रत्ययः तस्य अस् अवशिष्यते ङसिङसोश्च इत्यनेन पूर्वरूपं भवति पूर्वरूपमिति एकादेशः भवति गोस् सस्य ऋत्विसर्गे सति गोः इति रूपं सिद्धं भवति। षष्ठीद्विवचनस्य रूपं व्याख्यात्रा प्रदत्तं वर्तते तत्र मूले उक्तम् इत्यादि व्याख्यात्रा उक्तम् इत्यादि व्याख्यात्रापि तत्र इङ्गितं कृतं ततः अवशिष्टानि रूपाणि अपि कथयन् अस्ति किं गवोः अर्थात् षष्ठीविभक्तेः द्विवचनं तत्र ओस् इति भवति गो ओस् इत्यवस्थायां गो इत्यत्र यः ओकारः तस्य स्थाने अवादेशः भवति गव् ओस् गवोस् सस्य ऋत्विसर्गे सति गवोः इति रूपं भवति। समीचीनं। ततश्च बहुवचने गवाम् इति रूपं भवति तत्र गोशब्दात् आम् प्रत्ययः भवति गो इत्यत्र ओकारस्य अवादेशः भवति गव् आम् गवाम् इति रूपं सिद्धं भवति। सप्तमी विभक्तेः एकवचनस्य रूपं तत्र प्रदत्तं वर्तते व्याख्यात्रा गवि तत्रापि गोशब्दः ङि प्रत्ययः गो इत्यस्य ओकारस्य स्थाने अवादेशः गव् इ गवि इति रूपं तत्र सिद्धं भवति। ततश्च आम् तत्र द्विवचने षष्ठीद्विवचनवदेव रूपं भवति गवोः इति अर्थात् सप्तमी द्विवचनमपि गवोः इत्येव रूपं तत्र भवति इति भावः। तदनन्तरं बहुवचने तत्र गोषु इति रूपं भवति गोशब्दात् सुप्रत्ययः तस्य
षत्वं भवति गोषु इति रूपं सिद्धं भवति। सम्यक्। तत्र सम्बोधनविचारः न कृतः खलु। आं, सम्बोधने अपि अत्र तदेव गोसु हे गौः इति रूपं भवति सम्बोधने। गौः गावौ गावः इति पूर्वमुक्तं खलु णिद्वद्भावं विधाय। आं, तर्हि सम्बोधनमपि अत्र समानमेव वर्तते। सम्यक् णित्वात् वृद्धिः जायते, अतः हे गौः इति तत्र सम्भवति। वृद्धौ सत्यान् तत्र एङन्तत्वाभावात् ततः परतः विद्यमानस्य सु इत्यस्य लोपः न भवति इति भावः। समीचीनम् इति एतावान् विशेषः अस्मिन् गो इति शब्दे भवति। इदानीम् अग्रे पुनः एकः ओकारान्तः शब्दः तत्र चर्च्यमानः वर्तते। कथयति गोशब्दात् गोशब्दः ओकारान्तः स्त्रीलिङ्गः। द्यो शब्दः द्यो इति सः ओकारान्तः वर्तते, किञ्च स्त्रीलिङ्गः वर्तते, स्त्रीलिङ्गे भवति। स्त्रीलिङ्गः अयम् ओकारान्तः शब्दः, तर्हि अत्र कुतः तस्य चर्चा क्रियमाणा वर्तते इति चेत् अग्रे कथयति। तदग्रे कथयिष्यते, ततः पूर्वं कथयति। नाम स्त्रीलिङ्गत्वम्, अस्य स्त्रीलिङ्गत्वे मानं किम् इति चेत् तत्र कोशवाक्यं प्रदर्शयति। सुरलोको द्यौ दिवौ द्वे स्त्रियामित्यमरः इति। तत्र सुरलोकः द्यो, नाम अमरकोशे तत्र स्त्रीलिङ्गेषु अस्य द्योशब्दस्य परिगणनं कृतं वर्तते अस्मिन् श्लोके। तर्हि द्यो इति ओकारान्तः शब्दः स्त्रीलिङ्गे भवति इति अस्माभिः ज्ञातं। ततः तत्र अधुना पुल्लिङ्गे अस्माभिः शब्दः अत्र द्रष्टव्यः वर्तते। अतः तदर्थं कथयति। सु अर्थात् शोभना, व्याख्यानं पश्यन्तु। सु अर्थात् शोभना, द्यौः यस्य इति बहुव्रीहिः इति। शोभना द्यौः यस्य, द्यौः नाम द्युलोकः इति भावः। शोभना द्यौः यस्य इति बहुव्रीहौ पुल्लिङ्गः। नाम अत्र अत्र बहुव्रीहिसमासः वर्तते। पुल्लिङ्गत्वं च अस्य भवति अन्यपदार्थप्रधानत्वात्। शोभना द्यौः यस्य कस्यचन तत्र पुरुषस्य उक्तं बहुव्रीहौ पुल्लिङ्गः। तर्हि कः शब्दः सिद्धः भवति? सुद्यो। यदा द्यौहौ इत्यत्र मूलशब्दः द्यो इति ओकारान्तः स्त्रीलिङ्गे, परन्तु अधुना बहुव्रीहिः अत्र कृतः, अतः सुद्यो इति शब्दः तत्र ओकारान्तः स्त्रीलिङ्गत्वेन अस्माकं पुरतः उपस्थितः वर्तते। समीचीनम्। कथयति सुद्यो स् इत्यादि सर्वनामस्थाने गोतोणित् इति अप्राप्ते। नाम सुद्योस् इति इत्यत्र तत्र असर्वनामस्थाने तत्र गोतोणित् इत्यनेन किम् उक्तं? नाम तत्र गोशब्दात् परं सर्वनामस्थानं णिद्वद् स्यात्, एवं खलु। तर्हि अत्र तदेव खलु उच्यमानं वर्तते। नाम गोतोणित् इत्यनेन तत्र णिद्वद्भावः न प्राप्यमाणः वर्तते सर्वनामस्थानस्य, एवं खलु। सु औजस् अम् औट् षस् इत्यादि सर्वनामस्थाने प्रत्यये परतः अथवा इत्येतेषु सर्वनामस्थानसंज्ञकेषु प्रत्ययेषु परतः गोतोणित् नाम तेन णिद्वद्भावः न प्राप्यते। यतः प्रयोगः कः अपेक्षितः? प्रयोगः अपेक्षितः सुद्यौः, यथा गौः इति प्रयोगः खलु साधितः, तद्वत् सुद्यौः इति अपि प्रयोगः तत्र अपेक्षितः वर्तते। समीचीनं। परन्तु सः तदा एव भविष्यति यदा ततः परतः विद्यमानः सर्वनामस्थानसंज्ञकः प्रत्ययः तत्र णिद्वद्भावं प्राप्नोति।
परन्तु णिद्वद्भावः तु इतः पूर्वम् अस्माभिः गोतो णित् इति गोशब्दात् परतः विद्यमानस्य सर्वनामस्थानसंज्ञकस्य एव णिद्वद्भावः अस्माभिः पठितः। अत्र तु गोशब्दः नास्ति, अत्र तु सुद्यो शब्दः अस्ति। समीचीनम्। अतः णिद्वद्भावः न प्राप्यमाणः वर्तते, तर्हि किं वक्तव्यं? तदा तत्र एकं वचनम् अग्रे उच्यमानं वर्तते। कथयति? ओतोणिदिति वाच्यं। मूले पश्यन्तु, मूले वचनं प्रदत्तं वर्तते। ओतः णिदिति वाच्यं। गोतो णित् इति खलु सूत्रम् उक्तं। तत्र गोतः इति न कर्तव्यं, तत्र ओतः णित् इति कर्तव्यं। नाम गोशब्दात् परतः, नाम केवलात् गोशब्दात् परतः विद्यमानस्य एव तत्र णित्वं भवति इति न, परन्तु तत्र यः कोऽपि ओकारान्तः शब्दः वर्तते तस्मात् परतः विद्यमानस्य सर्वनामस्थानसंज्ञकस्य णिद्वद्भावः वक्तव्यः इति तस्य अर्थः। एवं खलु? तदेव कथयति। तस्य नाम एवं रीत्या परिवर्त्य यद् वचनम् उक्तं, नाम वार्तिके ओतः इति वक्तव्यम् इत्येवं रीत्या यद् वचनम् उक्तं, नाम वार्तिकेन सूत्रे गोतः इत्यस्य स्थाने ओतः इति वक्तव्यम् इति यदत्र उक्तं, तस्य अर्थं कथयति। नाम गोतः इति गकारम् अपनीय, नाम गोतः इत्यत्र गोत् इति शब्दे यः गकारः वर्तते तं गकारम् अपनीय, नाम तम् अपाकृत्य ओतोणित् इति वाच्यमित्यर्थः। तत्र ओतः णित् इति वक्तव्यम्। इदं वचनं सिद्धान्तपरकं वर्तते वा भाष्ये, अथवा वार्तिकपरं वर्तते वा इति सद्यः न कोऽपि कथयन्नस्ति। न च मूले उक्तं वर्तते, न च अत्र कथयन्नस्ति। अग्रे क्वचित् कथयति यदि तर्हि द्रक्ष्यामः। समीचीनम्। ओतोणित् इति वाच्यं। ततः कथयति, तत्र प्रमाणम् अनुपदमेव उक्तं, न त्विदं वार्तिकम्। नाम अत्र प्रमाणं पूर्वमुक्तम्। अत्र पश्यन्तु भवन्तः, पूर्वं गतपाठे अस्माभिः उक्तं खलु, तत्र शसेति गामिति परापि अचुङ् इति वृद्धिरिह न भवति आत्वस्य निर्वकाशतया तदपवादत्वादिति भाष्यं। न हि वृद्धिविषयादन्यत्र आत्वस्य प्रवृत्तिरस्तीति तदाशयः। न च द्योशब्दाद् अमि आत्वं सावकाशं गोतोणिदिति णित्वस्य तत्राभावे वृद्धेरप्रसक्तेरिति वाच्यम्। अस्मादेव भाष्यात् ओतोणित् इति णित्वस्य वक्ष्यमाणत्वेन तस्यापि वृद्धिविषयत्वादिति भावः। नाम तत्र भाष्यं यद्वर्तते, नाम तत्र उक्तं, न च द्योशब्दाद् अमि आत्वं सावकाशं गोतोणित् इति णित्वस्य तत्र अभावेन, तत्र गोतोणित् इत्यनेन तत्र णित्वमेव न प्रवर्तते, अतः वृद्धेः अप्रसक्तेः इति वाच्यं। नाम वृद्धेः प्रसक्तिरेव न भवति इति न तत्र वक्तव्यं। कुतः? अस्मादेव भाष्यात्। तत्र उक्तं खलु, अचोण्यणित् इति वृद्धिरिह न भवति आत्वस्य निर्वकाशतया तदपपादत्वादिति भावः। नाम आत्वं निर्वकाशत्वं प्राप्नोति, निर्वकाशतया, तर्हि आत्वमेव तत्र भवति। तर्हि इति यद् भाष्यम् अस्ति तद् भाष्यज्ञापकबलादेव तत्र वस्तुतः ओतोणित् इति गोतोणित् इति न, परन्तु ओतोणित् इत्येव वक्तव्यम् इति तत्र उक्तं खलु। णित्वस्य वक्ष्यमाणत्वेन तस्या वृद्धिविषयत्वात् इति भावः। तदेव अत्र कथयन्नस्ति व्याख्यातः। तच्च अस्माभिः गते पाठे पठितम्। अत्र तदेव कथयन्नस्ति किं नाम, तत्र प्रमाणम् अनुपदमेव उक्तं। नाम अस्य वचनस्य अथवा ओतोणिदिति वाच्यम् इत्यस्य वचनस्य ज्ञापकम् अथवा प्रमाणं तदस्माभिः पूर्वस्मिन् पाठे अथवा पूर्वम् उक्तमेव। अतः इदं वार्तिकम् अस्ति इति तु न शङ्कनीयम् इति भाष्यकारस्य व्यवहारं दृष्ट्वा आविष्कृतः कश्चन सिद्धान्तः वर्तते इति भावः। समीचीनं। कथयति, तत्र ओत् इति तप्रकरणं, नाम ओतोणित् इति यत् सूत्रं कृतं तत्र ओत् इति तप्रकरणं भवति। समीचीनं। ततः ओकारात् सर्वनामस्थानं णिदिति लभ्यते इति। ओकारात् परतः सर्वनामस्थानसंज्ञकः यः भवति तस्य णिद्वद्भावः भवति इति सूत्रार्थः अधुना ज्ञातः भवति इति भावः। कथयति, विहितेति। मूले उक्तं खलु, विहितविशेषणं च इति। एवं खलु।
नाम ओकारात् परतः नाम विहितविशेषणम् इत्यस्य कः अर्थः तद् कथयति नाम पूर्वं मूले उक्तं खलु ओतः णिदिति वाच्यम् इत्युक्तं खलु तदनन्तरं कथयति विहितविशेषणं च अर्थात् ओकारात् विहितं सर्वनामस्थानम् इत्येवम् ओतः इत्येतद् इत्येतद् विहितविशेषणम् आश्रयणीयम् इत्यर्थः नाम ओकारान्तात् सः विहितः भवेत् प्रत्ययः इति आश्रयणीयं तेनेति तेन नाम विहितविशेषणाश्रयणेन गोतः इति गकारम् अपनीय ओतः इति वचनेन इत्यर्थः मूले उक्तं खलु तेन नाम तेन इति गोतः इत्यत्र गकारस्य अपाकरणं कृत्वा ओतः इत्येतावता वचनेन एव इति अर्थः अत्र अवगतः भवति। ततः सुद्यौः इति रूपं सिद्धं भवति। अत्र विहितविशेषणत्वं कुतः उक्तम् अस्य नाम ओकारात् विहितस्य सर्वनामस्थानसंज्ञकस्य तत्र णिद्वद्भावः भवति इति सर्वनामस्थानम् इत्यस्य कृते विहितम् इति विशेषणं कुतः प्रदत्तं वर्तते इत्येतस्य कृते तत्र नाम अत्र किं स्वारस्यं किमर्थम् एवं रीत्या विहितविशेषणत्वम् उच्यमानं वर्तते तद् अचिरेण अग्रे स्पष्टीभविष्यति। तस्य प्रयोजनं किं तद् मूले अपि स्पष्टीकरिष्यते अग्रे अपि वक्ष्यते। समीचीनम्। अग्रे कथयति सुद्याम् इति आदौ तु सुद्यौः इति रूपं सिद्धं खलु तत्र सुद्यौः सुद्यावौ सुद्यावः सुद्यौः इत्यत्र तदेव अचम्यणिति इत्यनेन वृद्धिः भवति सुद्यो नाम ओ इति यः तत्र भवति तस्य स्थाने औकारः भवति इति भावः अतः तत्र सुद्यौः ततश्च सुद्यावौ सुद्यावः एवं रीत्या रूपाणि भवन्ति सुद्याम् इत्यादि सुद्याम् इत्यत्र तदेव यथा गाम् इति रूपं साधितं खलु तद्वत् अत्रापि औतोंशसोः इत्यनेन तद् आत्वं भवति पूर्वपरयोः स्थाने आत्वं भवति अतः सुद्याम् इति रूपं तत्र गाम् इतिवत् सिद्धं भवति इति भावः। व्याख्याता अग्रे कथयति गोशब्दवत् रूपाणि इति भावः नाम गोशब्दस्य यथा रूपाणि भवन्ति तद्वदेव अत्रापि रूपाणि भवन्ति इति अवगन्तव्यम् इति भावः। समीचीनं। तर्हि अन्यानि रूपाणि कथं हे सुद्यौः हे सुद्यावौ हे सुद्यावः द्वितीया उक्ता एव सुद्यां सुद्यावौ सुद्याः एवं रीत्या द्वितीया तृतीया सुद्यवा सुद्योभ्यां सुद्योभिः चतुर्थी सुद्यवे सुद्योभ्यां सुद्योभ्यः पञ्चमी सुद्योः सुद्योभ्यां सुद्योभ्यः षष्ठी सुद्योः सुद्यवोः सुद्यवोः सुद्यवां सत्यं सुद्यवां सप्तमी एकवचने सुद्यवि सुद्यवोः सुद्योषु इत्येवं रीत्या अत्र अस्य सुद्यो इति शब्दस्य अन्यानि अपि रूपाणि अस्माभिः अवगन्तव्यानि। समीचीनम्। अग्रे व्याख्याता कथयति हे भानो इति मूले पश्यन्तु मूले तत्र उक्तम् ओकारान्तात् विहितं सर्वनामस्थानम् इति व्याख्यानात् नेह इति इदानीं यत् पूर्वम् अस्माभिः उक्तं नाम ओतोणिदितिवाच्यम् इति विहितविशेषणं भवति नाम ओकारान्तादेव विहितः यः सर्वनामस्थानसंज्ञकः एवं खलु तस्य एव तत्र णिद्वद्भावः भवति इति तस्य सर्वनामस्थानम् इत्यस्य कृते विहितम् इति विशेषणं कुतः प्रदत्तं तस्य प्रयोजनम् इदानीं तत्र मूले पश्यन्तु भवन्तः
ओकारान्तात् विहितं सर्वनामस्थानम्। अत्र सर्वनामस्थानम् इत्यस्य विशेषणं किं वर्तते? विहितम् इति। अतः सर्वनामस्थानमत्र विहितविशेषणत्वं भजते इति भावः। ओतः णित् स्यात्। ओतः णिदिति वाच्यं नाम ओतः विहितं यत् सर्वनामस्थानसंज्ञकम्। ओतः विहितं सर्वनामस्थानसंज्ञकं नाम सर्वनामस्थानसंज्ञकम् इत्यस्य विहितमिति विशेषणदानेन किं तत्र विवक्ष्यते चेत् तदेव ओकारान्तात् विहितं सर्वनामस्थानकम् इति व्याख्यानात् नाम एवं रीत्या अत्र व्याख्यानमाश्रित्य ओतोणित् इत्येवं रीत्या सूत्रं क्रियते इति यदुक्तं तस्य सूत्रस्य च यः अर्थः एवं रीत्या तत्र अस्माभिः यः उच्यते ओकारान्तात् विहितं यत् सर्वनामस्थानं तेन इह णिद्वद्भावः न भवति इति भावः। समीचीनम्। भानुशब्दः एकः वर्तते। कथं रूपाणि? शम्भुवत्। भानुः भानवः शम्भुः शम्भवः इति वत्। तत्र सम्बोधने हे भानु इत्यस्ति। कथं सिद्ध्यति? भानु सुप्रत्ययः, ह्रस्वस्य गुणः। भानो सु, हे भानो सु, तदनन्तरम् एङ् इत्यनेन सु इत्यस्य लोपः भवति। हे भानो इति रूपं भवति। बहुवचने च हे भानवः इति रूपं भवति। एवं खलु? भानो अस् गुणः भवति। भानोस्, क्षन्तव्यः, भानो अस्, तदनन्तरं भानो इत्यत्र यः ओकारः तस्य अवादेशः भवति। भानव अस्, भानवस्, सुप्रत्ययः सस्य रुक्तविसर्गे सति भानवः इति रूपं सिद्धं भवति। सम्यक्। तर्हि विहितविशेषणत्वं यद् कथितं तस्य प्रयोजनम् अत्र वर्तते। तच्च अधुना अस्माभिः द्रष्टव्यं वर्तते। कथयति ओकारात् परं, पश्यन्तु, ओकारात् परं सर्वनामस्थानं णिदिति व्याख्याने तु नाम विहितविशेषणत्वं यदि न नोच्येत तर्हि किं स्यात् इति अत्र अवधानं कुर्वन्तु अवश्यं। पश्यन्तु, ओकारात् परं सर्वनामस्थानं णित् स्यात्। अयं सूत्रार्थः विहितविशेषणत्वरहितः। तर्हि विहितविशेषणत्वसहितः सूत्रार्थः कथं वदामि? पश्यन्तु, उभयत्र व्यत्यासं सूक्ष्मतया गृह्णन्तु। ओकारात् परं विहितं सर्वनामस्थानम्, अयमेव भेदः। ओकारात् परं सर्वनामस्थानं णित् स्यात्, णिद्वत् स्यात्। ओकारात् परं विहितं सर्वनामस्थानं णिद्वत् स्यात् इति उभयोः सूत्रार्थयोः कश्चन भेदः वर्तते। अत्र सर्वनामस्थानम् इत्यस्य कृते विहितविशेषणं प्रदत्तं वर्तते। तेन नाम विहितविशेषणदानेन अर्थभेदः कः उत्पद्यते भोः इति नावगम्यमानमस्ति अस्माभिः इति यदि भवतां मनसि अस्ति इति चेत् तर्हि तत्र नाम यः वस्तुतः मूलतः एव ओकारान्तः शब्दः वर्तते तस्मात् परतः विहितस्य सर्वनामस्थानसंज्ञकस्य णिद्वद्भावः भवति। यस्तु शब्दः मूलतः ह्रस्व उकारान्तः वर्तते, यथा भानु, परन्तु सम्बोधनादौ कथञ्चित् तस्य उकारस्य ओकारः जातः भवति। तादृशस्य ओ इत्यस्य तादृशात् ओ इत्यस्मात् परतः सर्वनामस्थानसंज्ञकस्य णिद्वद्भावः न भवेत् इति। एतदर्थम् अत्र विहितविशेषणत्वं व्याख्यानबलात् स्वीक्रियते इति भावः। समीचीनं। तदेव अत्र कथयति। नाम पुनः पश्यन्तु, ओकारात् परं सर्वनामस्थानं णिदिति व्याख्याने तु भानुशब्दात् सम्बुद्धौ ह्रस्वस्य गुणः इति गुणे ओकारे सति सोः ओकारात् परत्वात् णिद्वत्वे अत्र सम्बुद्धौ सुप्रत्ययः यः विहितः सः इदानीम् ओकारात् परतः भवति। तर्हि ओकारात् परत्वात् णिद्वत्वे नाम तस्य णिद्वद्भावः भवति। वृद्धौ औकारे तत्र भानो सु इत्यत्र भानो इत्यत्र ओकारस्य औकाररूपेण वृद्धिः स्यात् अचुण् इति इत्यनेन, यथा गौः द्यौः इत्यादिषु कृतं, सुद्यौः इत्यादिषु कृतं
कथयति एङः परत्वाभावात् यदि वृद्धिः जाता तर्हि एङः परत्वं न भवति अस्य कस्य सु इत्येतस्य तेन किम् इति चेत् तेन सुलोपाभावे नाम स्वोः लोपः न स्यात् तर्हि सुलोपाभावे ऋत्विसर्गयोः हे भानौः इति स्यात् इति एतादृशम् अनिष्टं रूपं तत्र वयं प्राप्नुयाम यत्तु नापेक्षितम् समीचीनं कथयति अतः विहितविशेषणमित्यर्थः अतः विहितविशेषणत्वम् अत्र उक्तम् इति भावः वयं पश्यन्तः स्मः भानुशब्दस्तु ओकारान्तः न अयं तु उकारान्तः एव वर्तते अतः समीचीनम् अग्रे कथयति ननु द्वितीयमपि रूपं तत्र प्रयोजनभूतं प्रदत्तं खलु मूले किं हे भानवः किमर्थम् एकमेव रूपं दातुं शक्यते स्म खलु प्रत्युदाहरणत्वेन अथवा विहितविशेषणस्य चारितार्थ्यं प्रदर्शयितुं हे भानो इति एकमेव रूपं तत्र दातुं शक्यते स्म हे भानवः इति कुतः प्रदत्तं परन्तु तत्र किमपि विवक्षितम् अस्ति इतोपि ग्रन्थकारस्य येन सह हे भानवः इति रूपम् अत्र वदन् अस्ति तर्हि किं विवक्षितम् अस्ति इति अस्माभिः अधुना द्रष्टव्यं वर्तते कथयति ननु एङ्ह्रस्वासम्बुद्धेः इत्यत्र एङ्ग्रहणसामर्थ्यादेव हे भानोः इत्यत्र णित्वं तत्प्रयुक्तवृद्धिश्च न भवति एवं खलु एङ्ह्रस्वासम्बुद्धेः इत्यत्र एङ्ग्रहणं खलु कृतं वर्तते तर्हि एङ्ग्रहणसामर्थ्यादेव हे भानोः इत्यत्र नाम हे भानोऽसु इत्यत्र णित्वम् अपि च तत्प्रयुक्तवृद्धिः चापि न भवति यदि विहितविशेषणं न क्रियते चेदपि एङ्ग्रहणसामर्थ्यात् णित्वं तत्प्रयुक्तवृद्धिः अपि निवृत्ता भविष्यति इति भावः कथयति अन्यथा एध्रस्वादित्येव ब्रूयात् इति एवं खलु एध्रस्वात् सम्बुद्धेः इत्येव कथयति स्म नाम एत् ह्रस्वात् नाम एकारात् ह्रस्वात् च परतः परन्तु तथा न उक्तवान् एङ् ह्रस्वात् सम्बुद्धेः इति उक्तवान् एङि च ओकारः अपि अन्तर्भवति अतः तत्र एङि ओकारस्यापि अन्तर्भावात् एङ्ग्रहणसामर्थ्यादेव प्रकृते अणितोद्भावः तत्प्रयुक्तवृद्धिकार्यञ्च निवृत्तं भवति इति तत्र एवं रीत्यापि समाधानं कर्तुं शक्यते खलु अतः कुतः विहितविशेषणत्वं कर्तव्यं तदेव कथयति अतः विहितविशेषणम् अनर्थकम् इति अस्वरसा इति अस्वारस्यादाः नाम हे भानु हे भानो इत्यादि प्रयोगे तत्र विहितविशेषणस्य तथा प्रयोजनं नास्ति भोः वस्तुतः प्रयोजनं यत्र वर्तते तद् अत्र वर्तते हे भानवः इत्यत्र हे भानो इत्यत्र किमर्थं प्रयोजनं नास्ति यतोहि तत्र एङ्ग्रहणसामर्थ्यादपि णित्वं तत्प्रयुक्तकार्यञ्च निवारयितुं शक्यते इति भावः परन्तु हे भानवः इति प्रथमाविभक्तेः बहुवचने णित्वं तत्प्रयुक्तकार्यञ्च निवारयितुं न शक्यते अतः तत्र णित्वनिवृत्त्यर्थं तदाश्रितं वृद्धिकार्यनिवृत्त्यर्थं च अचोन्यणितित्यनेन यत् कार्यं भवति तस्य निवृत्त्यर्थं तत्र अस्माभिः विहितविशेषणं कर्तव्यमेव इति भावः तत् कथयति अग्रे पश्यन्तु हे भानव इति कथयति तत्र जसि च इति गुणे भानु जस् भानु अस् इति स्थितिः भवति जसि च इत्यनेन गुणः भवति भानो अस् कथयति इति स्थिते ओतः परत्वात् ओकारात् परतः भवति जस् णिद्वत्वे नाम तस्य णिद्वत्वं स्यात् यदि विहितविशेषणत्वं नोच्येत तर्हि वृद्धौ आवादेशे एवं खलु वृद्धिः स्यात् आवादेशश्च स्यात् का स्थितिः स्यात् भानौ अस् आवादेशः भानाव् अस् भानावस् सस्यरूपविसर्गे सति भानावः इति स्यात् नाम इति रूपं तत्र सिद्धं स्यात् कथयति अतो विहितविशेषणमिति भावः अतः तत्र विहितविशेषणं करणीयं विहितविशेषणं तु यदि कृतं तर्हि तु तत्र यः प्रकृतितः मूलतः एव यः शब्दः ओकारान्तः वर्तते तस्मात् परतः विहितस्य सर्वनामस्थानसंज्ञकस्य एव णितोद्भावः भवति न तु मूलतः सः शब्दः उकारान्तः परन्तु गुणादीनाम् आश्रयणेन पश्चात् तस्य ओकारान्तत्वं कस्याञ्चित् स्थितौ दृश्यमानं वर्तते तादृशात् परतः विद्यमानस्य
णिद्वद्भावः सर्वनामस्थानस्य न भवतु तदर्थं विहितविशेषणं वक्तव्यम् इति भावः। सम्यक् इति एतावान् विषयः मूले उक्तः वर्तते। तत्र कथयति वस्तुतस्तु लक्षणप्रतिपदोक्तपरिभाषया हे भानो हे भानवः इत्यत्र पूर्वं परिभाषा पठिता खलु अस्माभिः लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणम् एवं खलु। कथयति इति परिभाषया हे भानो हे भानवः इत्यत्र णिद्वद्भाव उपपत्तेः णिद्वत्वाभावोपपत्तेः न णिद्वत्व अभाव उपपत्तेः नाम णिद्वद्भावः यः वर्तते तस्य अभावस्य उपपत्तेः विहितविशेषणत्वाश्रयणं व्यर्थमेव इति। लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणम् इति। भानो हे भानो अथवा भानो अस् इत्यत्र आगतः यः ओकारः सः प्रतिपदोक्तः। ओतोणिति इत्यत्र पठितः यः ओकारः सः लक्षणप्रतिपदो नैव, मया विपरीतम् उक्तं, पुनः पश्यन्तु। भानो हे भानो सु अथवा भानो जस् इत्यत्र भानो अस् इत्यत्र आगतः यः ओकारः सः लाक्षणिकः, सूत्रनिष्पन्नः। सूत्रे यः पठितः ओतोणित् सः तु प्रतिपदोक्तः। अतः लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणं भवति इति परिभाषया तत्र गुणादिना निष्पन्नः यः लाक्षणिकः ओकारः सः अत्र णिद्वद्भावं तत्प्रयुक्तवृद्धिकार्यं च कर्तुं गृहीतुं न शक्यते, अपि तु तत्र लाक्षणिकः क्षन्तव्यः प्रतिपदोक्तः एव ओकारः तत्र गृहीतः भवति इति कृत्वा तत्र विहितविशेषणत्वाश्रयणं नितान्तं व्यर्थं वर्तते, व्यर्थकार्यं कृतं वर्तते ग्रन्थकारेण अत्र इति भावः। इति व्याख्यातुः कथनं समीचीनं। सम्यक् इति तत्र सुद्यो इति शब्दः अन्यः कश्चन अस्माभिः ओकारान्तेषु अत्र पठितः। अग्रे किं कथयति व्याख्याता इति पश्यामः। उः शम्भुः इति उः इत्यस्य विवरणं शम्भुः इति। नाम उः इत्यस्य अर्थः तत्र शम्भुः भवति इति भावः। समीचीनम्। अग्रे कथयति व्याख्याता। उः स्मृतः येन इति विग्रहे बहुव्रीहिः। उः अर्थात् शम्भुः, सः स्मृतः, तत्र उः इत्यस्य अर्थः शम्भुः इत्यपि भवति, एतदर्थं कोशाः द्रष्टव्याः। तर्हि उः स्मृतः येन सः इति विग्रहे बहुव्रीहिः भवति। उः स्मृतः येन इति लौकिकविग्रहः। अलौकिकविग्रहः कथम्? उ सु स्मृत सु इत्ययम् अलौकिकविग्रहः। समीचीनं। ततः अग्रे कथयति निष्ठा इति नाम तत्र अलौकिकविग्रहानन्तरं समासः भवति। केन? अनेकमन्यपदार्थे। केन समासः? न कः समासः अनेन? बहुव्रीहि समासः। तदनन्तरं सुबोधातुप्रातिपदिकयोः इत्यनेन सुबुलुक् भवति। किम् अवशिष्यते? उ स्मृत इति अवशिष्यते। ततः कथयति निष्ठा इति स्मृतशब्दस्य पूर्वनिपातः बहुव्रीहौ क्तान्तम् अर्थात् तत्र निष्ठान्तं यद्भवति बहुव्रीहौ तस्य पूर्वनिपातः भवति इत्युच्यते। एवं खलु। अतः तत्र निष्ठान्तस्य नाम क्तप्रत्ययान्तस्य पूर्वनिपातः भवति स्मृत उ इति जायते। स्मृत उ इत्यवस्थायां तदिदं निष्ठासूत्रम् अस्माभिः बहुव्रीहिप्रकरणस्य अन्ते पठिष्यते। समीचीनम्। अग्रे कथयति आद्गुणः अनेन गुणः भवति। स्मृत उ इत्यनयोः गुणः भवति। पूर्वपरयोः स्थाने ओ इति एकादेशः भवति। स्मृतो इति कथयति तदेव अग्रे। स्मृतो इति रूपं, स्मृतो इति रूपं तत्र सिद्धं भवति। एवं खलु। कथयति ततः सुबुत्पत्तौ गोशब्दवत् रूपाणि
तदेव मूले पश्यन्तु। ऊः शम्भुः स्मृतः येन सः स्मृतौः इति। स्मृतौः स्मृतावौ स्मृतावः इति प्रथमा विभक्तिः वर्तते। सम्बोधने कथं हे स्मृतौः हे स्मृतावौ हे स्मृतावः। समीचीनं। द्वितीया विभक्तेः रूपाणि प्रदत्तानि वर्तन्ते। स्मृतां स्मृतावौ स्मृताः औतोंशसोः, यथा गां गावौ गावः गोशब्दवद्रूपाणि भवन्ति इति व्याख्यात्र उक्तं खलु। अतः स्मृतां स्मृतावौ स्मृताः, स्मृत स्मृतवा, ततश्च स्मृतवा स्मृतोभ्यां स्मृतोभिः, स्मृतवे स्मृतोभ्यां स्मृतोभ्यः, पञ्चमी स्मृतोः स्मृतोभ्यां स्मृतोभ्यः, षष्ठी स्मृतोः स्मृतवोः स्मृतोषु, नैव स्मृतवोः स्मृतवां, षष्ठी एषा, सप्तमी स्मृतवि स्मृतवोः स्मृतोषु इत्येवं रीत्या रूपाणि अत्र भविष्यन्ति। इत्यादि इत्यादि इत्यनेन अन्ये अपि शब्दाः अत्र द्रष्टव्याः इति बहवः। समीचीनं। तत्र व्याख्याता अग्रे किं कथयति इति पश्यामः। वस्तुतस्तु गोतोणित् इति सूत्रशेषतया द्योश्च वृद्धिर्वक्तव्या इत्येव वार्तिकं भाष्ये दृश्यते। गोतोणित् इत्यत्र सूत्रशेषतया द्योश्च वृद्धिर्वक्तव्या, द्यो इति शब्दस्य अपि वृद्धिः वक्तव्या इति। नाम गोशब्दस्य एव न, द्योशब्दस्य अपि वृद्धिः वक्तव्या। नाम द्योशब्दात् परतः सर्वनामस्थानसंज्ञकः यदि भवति तस्यापि तस्य णिद्वद्भावः वक्तव्यः, तदनन्तरम् अचुण्यणित्यनेन वृद्धिः वक्तव्या इति भावः। समीचीनं। नाम इत्येव वार्तिकं तत्र भाष्ये दृश्यते। कथयति औतोंशसोः इत्यत्र ओतोणिदिति तु न दृश्यते। तत्र तु तत्रापि ओतोणित् इति न दृश्यते। कथयति अतः अन्यद् ओकारान्तं प्रातिपदिकं नास्ति इत्याहुः। नाम अन्यविधं, नाम द्यो इति शब्दं विहाय गो इति शब्दं च विहाय अन्यः अन्यद् ओकारान्तं प्रातिपदिकं नास्ति एव इति कथयन्ति केचन विद्वांसः। अयं विचारः शेखरे उक्तः वा न वा इति द्रष्टव्यं। परन्तु व्याख्यात्रा केषाञ्चन अन्येषाम् अभिमतम् अथवा तेषां विचारः अत्र उपस्थापितः वर्तते। परन्तु अस्माभिः तु दीक्षितानुसारम् अत्र समन्वयनं कृतमेव। समीचीनम्। कथयति इत्योदन्ताः, नाम इत्येवं रीत्या ओकारान्ताः शब्दाः अत्र सम्पन्नाः भवन्ति। मूलेपि उक्तम् इत्योदन्ताः। तर्हि आदौ एकारान्ताः दृष्टाः, ओकारान्ताः दृष्टाः। अधुना वयम् अग्रे चिन्तयामः यदि, तर्हि पश्यामः यत् तत्र क्रमः वर्तते ऐ इत्यस्य शब्दस्य। अतः ऐकारान्तानां शब्दानां विषये इदानीं चर्चा भविष्यति। तत्र कथयति व्याख्याता अथैदन्ता निरूप्यन्ते। नाम अधुना इतः अग्रे ऐकारान्तपुल्लिङ्गशब्दाः ये वर्तन्ते तेषां निरूपणं क्रियते इति भावः। समीचीनं। ततः कथयति रै शब्दो धनवाची इति कश्चन शब्दः वर्तते, ऐकारान्तः वर्तते, रै इति धनार्थे प्रयुज्यते। तत्र कोशप्रामाण्यमपि ददाति। अर्थ रै विभवा अपि इत्यमरः। कथयति तस्य हलादिविभक्तिषु विशेषं दर्शयति। नाम हलादिः विभक्तिः यदा परतः भवति तदा तत्र कः विशेषः इति उच्यते। ततः नाम एतत् सूत्रम्, अस्य सूत्रस्य अर्थं दृष्ट्वैव ततः परं तत्र उदाहरणमपि कथयिष्यति। तत्र च प्रथमा एव विभक्तिः, नाम प्रथमाविभक्तेः एकवचनमेव तत्र हलादित्वं भजते। यथा सुप्रत्ययः तस्य स् अवशिष्यते, व्यपदेशीयभावेन सह स्वस्य एव आदित्वं भजते इति भावः। समीचीनं। ततः तत्र सूत्रम् अस्ति, सूत्रं पश्यामः। सूत्रं वर्तते एवं रायो हलि इति। तत्र
रायः इति एकं पदं भवति सूत्रे। इदं सूत्रं तत्र इदं पदं तत्र षष्ठीविभक्तेः एकवचनान्तं भवति। षष्ठीविभक्तिः एकवचनं च। ततः अग्रिमं पदं तत्र भवति हलि। सप्तमी विभक्तेः एकवचनान्तं च तत् पदं भवति। समीचीनं। वयं पश्यन्तः स्मः सप्तमाध्यायस्य द्वितीयपादस्य 85तमम् इदं सूत्रं भवति। व्याख्याता कथयति राय इति रै शब्दस्य षष्ठ्यन्तं तदुक्तमेव। अष्टन आविभक्तौ इत्यतः आ इति विभक्तौ इति च अनुवर्तते। अष्टाध्याय्याम् अस्मिन् क्रमे तत्र सूत्रमिदं पठितं भवति। अष्टन आविभक्तौ तदिदं च सूत्रम् अस्माभिः तत्र संज्ञाप्रकरणे अपि चर्चितम् आसीत्। परिभाषाप्रकरणे प्रायः अन्ते। समीचीनं। ततः तत्र अग्रे कथयति हलि इत्यनेन विभक्तौ इति विशेष्यते। नाम हलि इति यत् पदं वर्तते तेन पदेन सह विभक्तौ इति यत् पदं वर्तते तद् विशेष्यते। विभक्तिः विशेष्यं। कीदृशी विभक्तिः? हलादिः विभक्तिः। अतः हलि इति तस्य विशेषणपदं भवति इति भावः। अतः तदादिविधिः नाम तदन्तविधिः प्राप्तः येन विधिस्तदन्तस्य, परन्तु तदन्तविधिं प्रबाध्य प्रकृते तदादिविधिर्भवति इति भावः। कथयति तदाह रै शब्दस्य इत्यादिना। एवं खलु। तत्र मूले पश्यन्तु। रै शब्दस्य आकारः अन्तादेशः स्यात् हलि विभक्तौ इति। एवं खलु। नाम रै इत्यत्र यः ऐ अस्ति तस्य स्थाने आ इति अन्तादेशः भवति। यदा तादृशी विभक्तिः परतः भवति यस्याः या विभक्तिः हलादिः अर्थात् व्यञ्जनादिः भवति इति भावः। अग्रे कथयति हलग्रहणात् अचि आत्मन्न। हलग्रहणं कृतमत्र सूत्रे इति कृत्वा अजादिः विभक्तिः यत्र यत्र परतः भविष्यति रै शब्दात् तत्र इदम् आत्मन्न। परन्तु तदेव कथयति किन्तु आयादेश एव इत्यतः आह किन्तु आयादेश एव भवति। अतः कथयति अचीति अच्यादेशः अच्यायादेशः इति पश्चात् वक्ष्यते। परन्तु ततः पूर्वं प्रथमाविभक्तेः एकवचनस्य रूपं मूले प्रदत्तं वर्तते राः। तद् व्याख्यातः पश्चात् कथयन्नस्ति। तर्हि रै इति शब्दः तस्मात् सुप्रत्ययः रायो हलि इत्यनेन सूत्रेण रै इत्यत्र विद्यमानस्य ऐकारस्य स्थाने आत्वं विधीयते। अतः रा ततश्च तत्र सु सस्य ऋत्वविसर्गे सति राः इति प्रथमाविभक्तेः एकवचने रूपम् इदं सम्पन्नं भवति। ततः तत्र तदेव अग्रे उक्तम् आत्वे ऋत्वविसर्गौ नाम आत्वं भवति ततः ऋत्वं भवति ततश्च अस्य विसर्गः भवति इति। तदिदं रूपम् अस्माभिः साधितमेव। कथयति अचि आयादेशमुदाहरति। मूले उक्तं खलु अच्यायादेशः नाम अचि अजादिविभक्तिः यदि परतः तदा तु आयादेशः एव भवति इति भावः। तत्र रै औ ऐ स्थाने आयादेशः ऋ आय औ रायौ बहुवचने जस् भवति तस्य अस् अवशिष्यते आयादेशः रायः इति रूपं सिद्ध्यति इत्यादीति। तत्र द्वितीयाविभक्तेः रूपाणि मूले प्रदत्तानि वर्तन्ते। रायं रायौ रायः सर्वत्रापि अजादिविभक्तिः परतः भवति अतः सर्वत्र आयादेशः। अतः रायं रायौ रायः इत्येवं रूपाणि भवन्ति। तृतीयाविभक्तेः एकवचने राया इति रूपं दत्तं वर्तते। रै टा आ इति अवशिष्यते रा राय आ राया इति भवति। द्विवचने राभ्यां बहुवचने तत्र राभिः
तद् रूपं व्याख्यात्रा प्रदत्तं वर्तते राभिः। चतुर्थीविभक्तेः एकवचने रै ए आयादेशः राय ए राये इति रूपं तत्र सिद्धं भवति। समीचीनं। ततः द्विवचने राभ्यां तत्र आत्वं भवति, यतः हलादिविभक्तिः परतः वर्तते। राभिः इत्यत्रापि आत्वं, पुनश्च किञ्च तृतीयद्विवचने अपि आत्वं राभ्याम् इति, तदपि न विस्मर्तव्यं। सम्यक्। बहुवचने अपि आत्वं भवति राभ्यः। पञ्चमी विभक्तेः एकवचने आयादेशः रै अस् इत्यवस्थायां राय अस् रायः इति रूपं सिद्धं भवति। द्विवचने भ्याम् इति प्रत्ययः परतः भवति, अतः आत्वं भवति राभ्यां। बहुवचने अपि राभ्याम् आत्वं भवति, अतः राभ्यः इति रूपं सिद्धं भवति। षष्ठीविभक्तेः एकवचने ङस् परतः भवति, अतः पञ्चमी विभक्तेः एकवचने यथा रूपं तद्वत् अत्रापि रायः इति। द्विवचने रायोः रै ओस् ऐकारस्य आयादेशः राय ओस् रायोस् सस्य ऋत्वविसर्गे सति रायोः इति सिद्ध्यति। बहुवचने रायां रै आम् ऐकारस्य आयादेशः ऋ आय आं रायाम् इति रूपं सिद्धं भवति। सप्तमी विभक्तेः एकवचनरूपं दत्तं रायि आयादेशः तावदेव राय इ रायि। द्विवचने रायोः ओसि सति आयादेशः। सुप् प्रत्ययः यदा परतः भवति सः हलादिः वर्तते, अतः आत्वं भवति ऋ आसु रासु इति रूपं सिद्धं भवति। अग्रे कथयति रैशब्दः छान्दसः इति भाष्यं। नाम वेदे एव अस्य प्रयोगः वर्तते इति भाष्ये लिखितं वर्तते। क्यजन्तः एव छान्दसः इति पक्षान्तरं। तत्र उच्यते क्यच् प्रत्ययान्तः यः रैशब्दः वर्तते सः एव छान्दसः वर्तते, क्यजन्तः यः नास्ति सः तु लौकिकः अपि भवितुमर्हति इति अन्यः पक्षः अपि भाष्ये उक्तः वर्तते। तं पक्षमादाय तत्र दीक्षितेन सः शब्दः अत्र उदाहृतः। अग्रे कथयति इत्यैदन्ताः। नाम एवं रीत्या ऐकारान्तशब्दाः एतावन्ताः अत्र सम्पन्नाः इति भावः। समीचीनं। मूले अपि उक्तम् इत्यैदन्ताः। समीचीनं। ततः अग्रे कथयति अथ औदन्ताः निरूप्यन्ते। नाम औकारान्ताः शब्दाः न कथ्यन्ते। तत्र एकः शब्दः ग्लौ शब्दश्चन्द्रवाचि, नाम चन्द्रार्थे ग्लौ शब्दः प्रयुज्यते। तत्र कथयति ग्लौर्मृगाङ्कः कलानिधिः इत्यमरः। नाम कोशे अपि उक्तम्। अतः अग्रे कथयति तस्य हलादौ न कश्चित् विकारः। नाम हलादिप्रत्ययः यदा परतः भवति तदा सः तथैव तिष्ठति, यः कोऽपि विकारः नास्ति। अचितु आवादेशः इति मत्वा आह। नाम अजादिविभक्तिः यदा परतः भवति तदा तु आवादेशः भविष्यति इति भावः। अतः ग्लौः ग्लावौ ग्लावः इति प्रथमा विभक्तिः। प्रथमाविभक्तेः एकवचने सुप्रत्ययः सस्य ऋत्वविसर्गे सति ग्लौः, द्विवचने औ प्रत्यये परतः सति आवादेशः, तावदेव। अतः केन आवादेशः एचोयवायावः इत्यनेन। अतः ग्लावौ बहुवचने ग्लावः इति रूपं द्वितीयाविभक्तेः रूपाणि ददाति, परन्तु सम्बोधने अत्र रूपं भविष्यति हे ग्लौः हे ग्लावौ हे ग्लावः इत्येवं। समीचीनं। द्वितीयाविभक्तेः एकवचनस्य रूपाणि यच्छति ग्लावं ग्लावौ ग्लावः एवं रीत्या। तत्रापि तदेव टा विभक्ति परतः तत्र आवादेशः भवति। चतुर्थीविभक्तेः एकवचने अपि आवादेशः भविष्यति। तत्र नैव तृतीयायां ग्लावा इति रूपं खलु एकवचने ग्लावा, द्विवचने ग्लौभ्यां, त्रिवचने बहुवचने ग्लौभिः। चतुर्थीविभक्तेः एकवचने ग्लावे आवादेशः तावानेव विशेषः, ग्लौभ्यां ग्लौभ्यः। पञ्चमी विभक्तेः एकवचने ग्लावः ग्लौभ्यां ग्लौभ्यः, अस्प्रत्यये परतः आवादेशः तावदेव एकवचने। षष्ठ्यां ग्लावः ग्लावोः ग्लावां, ग्लावः असि परतः आवादेशः, ग्लावोः ओसि परतः आवादेशः, ग्लावाम् इति आमि परतः आवादेशः तावदेव। सप्तम्याः एकवचने ङि प्रत्यये परतः आवादेशः, ग्लावि ओसि परतः आवादेशः, ग्लावोः सुप्रत्यये परतः ग्लौषु इति रूपं सिद्धं भवति इति भावः। समीचीनम्। अग्रे कथयति ननु औतोंशसोः इत्यत्र ओदग्रहणेन सावर्ण्यात् औकारस्यापि ग्रहणात् अंशसोः ग्लौशब्दस्य आत्मं कुतः न स्यादित्यत आह। औतोंशसोः इति न प्रवर्तते। एवं खलु तत्र उक्तं खलु
नाम औतोंशसोः इत्यत्र ओदग्रहणे नाम तत्र ओत् आ ओतशसो आ ओत अंशसोः इति खलु उक्तं। तत्र उच्यते सावर्ण्यात् औकारस्यापि ग्रहणात्। सावर्ण्यात् नाम सावर्ण्यवशात् तत्र ओ इत्यनेन औकारस्यापि ग्रहणं खलु स्यात्, एवं खलु। ग्रहणात् अंशसोः ग्लौ शब्दस्य नाम अमि परतः शसि परतः च आत्वं कुतः न स्यात्, अत्रापि आत्वं कुतः न भवेत्। आत्वं यदि स्यात् तर्हि गाम् इतिवत् ग्लाम् इति रूपं स्यात्। द्वितीयविभक्तेः एकवचने। बहुवचने च तत्र ग्लावः इति स्थाने ग्लाः इति रूपं स्यात् इत्यतः आह किमाह औतों शसोः इति इह न प्रवर्तते, नाम तस्य सूत्रस्य अत्र प्रवर्तनं न भवति। समीचीनं। कुतः कथयति अय्यौच् इति सूत्रेण ओदौतोः सावर्ण्याभावज्ञापनात्। मूले पश्यन्तु नाम अय्यौच् इति सूत्रारम्भसामर्थ्यात् एकारस्य ऐकारस्य ओकारस्य औकारस्य च मितः सावर्ण्यं न भवति इति अस्माभिः संज्ञाप्रकरणे अपि पठितम् आसीत्। सम्यक्। अतः कथयति किं कथयति व्याख्याता कथयति अय्यौच् इत्यादिग्रन्थस्तु संज्ञाप्रकरणे व्याख्यातः। तदेव अत्र यः सिद्धान्तः मूले उक्तः नाम सावर्ण्यं न भवति इति संज्ञाप्रकरणे अस्माभिः विस्तरेण व्याख्याता कृता वर्तते। अग्रे कथयति एवं नाम एवं रीत्या जनान अवति इति जनौः जन उपपदपूर्वकात् अवरक्षणे इति धातुः जन अव तत्र क्विप् प्रत्ययः भवति। सम्यक्। तत्र क्विपि सति तत्र कथयति अग्रे ज्वरत्वर इत्यूढ् अर्थात् एकं सूत्रं वर्तते षष्ठाध्यायस्य चतुर्थपादस्य 20 सूत्रं ज्वरत्वरस्त्रीव्यविमवामुपधायाश्च इति। तेन सूत्रेण प्रकृते व स्थाने ऊठ् इति भवति। सम्यक्। का स्थितिः जायते नाम वकारस्य ऊ इति भवति, ऊठः ऊ इति अवशिष्यते। का स्थितिः जायते जन अ उ एते धत्तिउड्सु इत्यनेन वृद्धिः भवति, नाम अ उ अनयोः स्थाने वृद्धिः औ इति भवति। का स्थितिः जायते जन औ इति मेलनेन तत्र जनौ इति शब्दः सिद्धः भवति। जनौ इत्यस्मात् सुप्रत्ययः भवति जनौः इति रूपं सिद्धं भवति। जनौ जनावौ जनावः इत्यादीनि रूपाणि तत्र भवन्ति सम्बोधने। हे जनौः हे जनावौ हे जनावः। तत्र जनावः इत्यनेन जनाव् इति उर्दुशब्दः अपि मया स्मृतः। एवं खलु। परन्तु तत्र साक्षात् अयमेव अर्थः न भवति, तत्रापि आदरार्थे उपयुज्यते। परन्तु अत्र तु जनौ इत्यस्य बहुवचने अस्ति जनावः इति। द्वितीया जनावं जनावौ जनावः, तृतीया जनावा जनौभ्यां जनौभिः, चतुर्थी जनावे जनौभ्यां जनौभ्यः, पंचमी जनावः जनौभ्यां जनौभ्यः, षष्ठी जनावः जनावोः जनावां, सप्तमी जनावि जनावोः जनौषु इत्येवं रीत्या तत्र रूपाणि अवगन्तव्यानि। समीचीनम्। अत्र पश्यन्तु मूले किमुक्तं नाम एकः विचारः अत्र मम बुद्धौ आगतः। नाम उक्तं खलु अय्यौच् नाम ततः पूर्वम् उक्तं खलु औतोंशसोः इति ओदग्रहणेन सावर्ण्यात् औकारस्यापि ग्रहणात् अंशसोः ग्लौ शब्दस्य आत्वं कुतो न स्यात् इति। परन्तु तत्र तपरकरणं कृतं खलु, तपरकरणसामर्थ्यादेव औकारस्यापि निवृत्तिः भवितुमर्हति खलु। कुतः तत्र संज्ञाप्रकरणे पठितः सिद्धान्तः तत्र आश्रयणीयः नाम तपरकरणं नास्ति चेदपि अत्र ओकारस्य औकारः सवर्णी न भवति इति अत्र विचारः प्रकटितः वर्तते। अथवा तपरकरणम् अत्र मुखसुखार्थम् अस्ति इति वा वक्तव्यं। तथा चेत् मुखसुखार्थं चेत् तर्हि तु ओकारेण औकारस्य ग्रहणं स्यात्, परन्तु तथापि ग्रहणं न भवति। कुतः? यतोहि अय्यौच् इति पृथक् सूत्रारम्भसामर्थ्यात् एकारस्य ऐकारस्य च ओकारस्य औकारस्य च मिथः सावर्ण्यं न भवति इति एवं रीत्या वा अत्र समन्वयनं कर्तव्यम्। अग्रे कथयति इत्यौदन्ताः। अग्रे कथयति व्याख्याता इति श्री वासुदेवदीक्षितविदुषा विरचितायां सिद्धान्तकौमुदी व्याख्यायां बालमनोरमायाम् अजन्तपुल्लिङ्गनिरूपणं समाप्तम्। मूले च कथयति इत्यजन्तपुल्लिङ्गप्रकरणम्। एवञ्च अजन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे अन्तिमः एषः पाठः
सम्पन्नताङ्गतः 90तमः एषः पाठः। पाठानां 90 महत्प्रकरणमिदम् अस्माभिः पठितम्। अत्रैव उपसंहरामः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। शब्दाधिकारस्य अथवा षड्लिङ्गप्रकरणस्य द्वितीयम् अवान्तरप्रकरणमजन्तस्त्रीलिङ्गप्रकरणं पुरस्कृत्य अग्रिमे पाठे पुनः उपस्थिताः भविष्यामः। पुनः नमः सर्वेभ्यः श्रोतृभ्यः।